ये नद्यौः पृथिवी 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 चान्तरिक्षं च ये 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 ये नद्यौः पृथिवी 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 चान्तरिक्षं च ये पर्वताः प्रदिशो दिशश्च पर्वताः प्रदिशो दिशश्च पर्वताः प्रदिशो दिशश्च पर्वताः प्रतिजो दिशश्च पर्वताः प्रदिशो दिशश्च पर्वताः प्रदिशो दिशश्च पर्वताः प्रदिशो दिशश्च पर्वताः प्रतिशो दिशश्च ये नद्यौः पृथिवी चान्तरिक्षं च ये ये नद्यौः पृथिवी चान्तरिक्षं च ये पर्वताः प्रदिशो दिशश्च पर्वताः प्रदिशो दिशश्च ये नद्यौः पृथिवी चान्तरिक्षं च ये पर्वताः प्रदिशो दिशश्च ये नद्यौः पृथिवी चान्तरिक्षं च ये पर्वताः प्रदिशो दिशश्च ये नद्यौः पृथिवी चान्तरिक्षं च ये पर्वताः प्रदिशो दिशश्च ये नद्यौः पृथिवी चान्तरिक्षं च ये पर्वताः प्रदिशो दिशश्च ये नद्यौः पृथिवी चान्तरिक्षं च ये पर्वताः प्रदिशो दिशश्च ये नद्यौः पृथिवी चान्तरिक्षं च ये पर्वताः प्रदिशो दिशश्च ये नद्यौः पृथिवी चान्तरिक्षं च ये पर्वताः प्रदिशो दिशश्च ये नद्यौः पृथिवी चान्तरिक्षं च ये पर्वताः प्रदिशो दिशश्च ये नद्यौः पृथिवी चान्तरिक्षं च ये पर्वताः प्रदिशो दिशश्च ये नद्यौः पृथिवी चान्तरिक्षं च ये पर्वताः प्रदिशो दिशश्च ये नद्यौः पृथिवी चान्तरिक्षं च ये पर्वताः प्रदिशो दिशश्च ये नद्यौः पृथिवी चान्तरिक्षं च ये पर्वताः प्रदिशो दिशश्च ये नद्यौः पृथिवी चान्तरिक्षं च ये पर्वताः प्रदिशो दिशश्च ये नद्यौः पृथिवी चान्तरिक्षं च ये पर्वताः प्रदिशो दिशश्च ये नद्यौः पृथिवी चान्तरिक्षं च ये पर्वताः प्रदिशो दिशश्च ये नद्यौः पृथिवी चान्तरिक्षं च ये पर्वताः प्रदिशो दिशश्च ये नद्यौः पृथिवी चान्तरिक्षं च ये पर्वताः प्रदिशो दिशश्च ये नद्यौः पृथिवी चान्तरिक्षं च ये पर्वताः प्रदिशो दिशश्च ये नद्यौः पृथिवी चान्तरिक्षं च ये पर्वताः प्रदिशो दिशश्च ये नद्यौः पृथिवी चान्तरिक्षं च ये पर्वताः प्रदिशो दिशश्च ये नद्यौः पृथिवी चान्तरिक्षं च ये पर्वताः प्रदिशो दिशश्च ये नेदं जगत्व्याप्तम् ये नेदं जगद्व्याप्तम् ये नेदं जगत्व्याप्तम् ये नेदं जगद्व्याप्तम् ये नेदं जगत्व्याप्तम् ये नेदं जगद्व्याप्तम्
प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु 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 येनेदं जगत्व्याप्तं प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु येनेदं जगद्व्याप्तं प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु येनेदं जगत्व्याप्तं प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु येनेदं जगद्व्याप्तं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु येनेदं जगत्व्याप्तं प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु येनेदं जगद्व्याप्तं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु येनेदं जगत्व्याप्तं प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु येनेदं जगद्व्याप्तं प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु येनेदं जगत्व्याप्तं प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु येनेदं जगद्व्याप्तं प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु येनेदं जगत्व्याप्तं प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु येनेदं जगद्व्याप्तं प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु येनेदं जगत्व्याप्तं प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु येनेदं जगद्व्याप्तं प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु येनेदं जगत्व्याप्तं प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु येनेदं जगद्व्याप्तं प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु येनेदं जगत्व्याप्तं प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु येनेदं जगद्व्याप्तं प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु येनेदं जगत्व्याप्तं प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु येनेदं जगत्व्याप्तं प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु येनेदं जगत्व्याप्तं प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु येन द्यौः पृथिवी चान्तरिक्षं च ये पर्वताः प्रदिशो दिशश्च येनेदं जगद्व्याप्तं प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु येन द्यौः पृथिवी चान्तरिक्षं च ये पर्वताः प्रदिशो दिशश्च येनेदं जगत्व्याप्तं प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु येन द्यौः पृथिवी चान्तरिक्षं च ये पर्वताः प्रदिशो दिशश्च येनेदं जगत्व्याप्तं प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु ये मनोहृदयै ये मनोहृदयै ये मनोहृदयै ये मनोहृदयै ये मनोहृदयै ये मनोहृदयै ये च देवा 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 ये मनोहृदयै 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 ये च देवा ये दिव्या आपो ये दिव्या आपो ये दिव्या आपो ये दिव्या
दिव्या आपो ये दिव्या आपो ये दिव्या आपो ये सूर्यरश्मिः ये सूर्यरश्मिः ये दिव्या आपो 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 ये सूर्यरश्मिः ये मनोहृदयै ये च देवा ये मनोहृदयै ये च देवा ये दिव्या आपो ये सूर्यरश्मिः ये दिव्या आपो ये सूर्यरश्मिः ये मनोहृदयै ये च देवा ये दिव्या आपो ये सूर्यरश्मिः ये मनोहृदयै ये च देवा ये दिव्या आपो ये सूर्यरश्मिः ये मनोहृदयै ये च देवा ये दिव्या आपो ये सूर्यरश्मिः ये मनोहृदयै ये च देवा ये दिव्या आपो ये सूर्यरश्मिः ये मनोहृदयै ये च देवा ये दिव्या आपो ये सूर्यरश्मिः ये मनोहृदयै ये च देवा ये दिव्या आपो ये सूर्यरश्मिः ये मनोहृदयै ये च देवा ये दिव्या आपो ये सूर्यरश्मिः ये मनोहृदयै ये च देवा ये दिव्या आपो ये सूर्यरश्मिः ये मनोहृदयै ये च देवा ये दिव्या आपो ये सूर्यरश्मिः ये मनोहृदयै ये च देवा ये दिव्या आपो ये सूर्यरश्मिः ये मनोहृदयै ये च देवा ये दिव्या आपो ये सूर्यरश्मिः ये मनोहृदयै ये च देवा ये दिव्या आपो ये सूर्यरश्मिः ये मनोहृदयै ये च देवा ये दिव्या आपो ये सूर्यरश्मिः ये मनोहृदयै ये च देवा ये दिव्या आपो ये सूर्यरश्मिः ये मनोहृदयै ये च देवा ये दिव्या आपो ये सूर्यरश्मिः ये मनोहृदयै ये च देवा ये दिव्या आपो ये सूर्यरश्मिः ये मनोहृदयै ये च देवा ये दिव्या आपो ये सूर्यरश्मिः ये मनोहृदयै ये च देवा ये दिव्या आपो ये सूर्यरश्मिः ये मनोहृदयै ये च देवा ये दिव्या आपो ये सूर्यरश्मिः ये मनोहृदयै ये च देवा ये दिव्या आपो ये सूर्यरश्मिः ये मनोहृदयै ये च देवा ये दिव्या आपो ये सूर्यरश्मिः ते श्रोत्रे चक्षुषी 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 सञ्चरन्तन् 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 तन्मे मनः शिवसङ्कल्पमस्तु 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 ते श्रोत्रे चक्षुषे सञ्चरन्तन् तन्मे मनः शिवसङ्कल्पमस्तु ते श्रोत्रे चक्षुषी सञ्चरन्तन् तन्मे मनः शिवसङ्कल्पमस्तु ते श्रोत्रे चक्षुषे सञ्चरन्तन् तन्मे मनः शिवसङ्कल्पमस्तु ते श्रोत्रे
श्रोत्रे चक्षुषी सञ्चरन्तं तन्मे मनः शिवसङ्कल्पमस्तु ते श्रोत्रे चक्षुषे सञ्चरन्तं तन्मे मनः शिवसङ्कल्पमस्तु ते श्रोत्रे चक्षुषी सञ्चरन्तं तन्मे मनः शिवसङ्कल्पमस्तु ते श्रोत्रे चक्षुषे सञ्चरन्तं तन्मे मनः शिवसङ्कल्पमस्तु ते श्रोत्रे चक्षुषी सञ्चरन्तं तन्मे मनः शिवसङ्कल्पमस्तु ते श्रोत्रे चक्षुषे सञ्चरन्तं तन्मे मनः शिवसङ्कल्पमस्तु ते श्रोत्रे चक्षुषी सञ्चरन्तं तन्मे मनः शिवसङ्कल्पमस्तु ते श्रोत्रे चक्षुषे सञ्चरन्तं तन्मे मनः शिवसङ्कल्पमस्तु ते श्रोत्रे चक्षुषी सञ्चरन्तं तन्मे मनः शिवसङ्कल्पमस्तु ते श्रोत्रे चक्षुषे सञ्चरन्तं तन्मे मनः शिवसङ्कल्पमस्तु ते श्रोत्रे चक्षुषी सञ्चरन्तं तन्मे मनः शिवसङ्कल्पमस्तु ते श्रोत्रे चक्षुषे सञ्चरन्तं तन्मे मनः शिवसङ्कल्पमस्तु ते श्रोत्रे चक्षुषी सञ्चरन्तं तन्मे मनः शिवसङ्कल्पमस्तु ते श्रोत्रे चक्षुषे सञ्चरन्तं तन्मे मनः शिवसङ्कल्पमस्तु ते श्रोत्रे चक्षुषी सञ्चरन्तं तन्मे मनः शिवसङ्कल्पमस्तु ते श्रोत्रे चक्षुषे सञ्चरन्तं तन्मे मनः शिवसङ्कल्पमस्तु ते श्रोत्रे चक्षुषे सञ्चरन्तं तन्मे मनः शिवसङ्कल्पमस्तु ते श्रोत्रे चक्षुषे सञ्चरन्तं तन्मे मनः शिवसङ्कल्पमस्तु ये मनो हृदये ये च देवा ये दिव्या आपो ये सूर्यरश्मिः ते श्रोत्रे चक्षुषी सञ्चरन्तं तन्मे मनः शिवसङ्कल्पमस्तु ये मनोहृदये ये च देवा ये दिव्या आपो ये सूर्यरश्मिः ते श्रोत्रे चक्षुषे सञ्चरन्तं तन्मे मनः शिवसङ्कल्पमस्तु ये मनोहृदये ये च देवा ये दिव्या आपो ये सूर्यरश्मिः ते श्रोत्रे चक्षुषे सञ्चरन्तं तन्मे मनः शिवसङ्कल्पमस्तु अचिन्त्यं च अचिन्त्यं च अचिन्त्यं च अचिन्त्यं च अचिन्त्यं च अचिन्त्यं च प्रमेयं च व्यक्ता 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 व्यक्तपरं च यत् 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 अचिन्त्यं च अचिन्त्यं च प्रमेयं च व्यक्ता प्रमेयं च व्यक्ता व्यक्तपरं च यत् व्यक्तपरं च यत् अचिन्त्यं च प्रमेयं च व्यक्ता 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 व्यक्तपरं च यत्
अचिन्त्यं च प्रमेयं च व्यक्ताव्यक्तपरं च यत् अचिन्त्यं च प्रमेयं च व्यक्ताव्यक्तपरं च यत् अचिन्त्यं च प्रमेयं च व्यक्ताव्यक्तपरं च यत् अचिन्त्यं च प्रमेयं च व्यक्ताव्यक्तपरं च यत् अचिन्त्यं च प्रमेयं च व्यक्ताव्यक्तपरं च यत् अचिन्त्यं च प्रमेयं च व्यक्ताव्यक्तपरं च यत् अचिन्त्यं च प्रमेयं च व्यक्ताव्यक्तपरं च यत् अचिन्त्यं च प्रमेयं च व्यक्ताव्यक्तपरं च यत् अचिन्त्यं च प्रमेयं च व्यक्ताव्यक्तपरं च यत् अचिन्त्यं च प्रमेयं च व्यक्ताव्यक्तपरं च यत् अचिन्त्यं च प्रमेयं च व्यक्ताव्यक्तपरं च यत् सूक्ष्मात् सूक्ष्मतरं ज्ञेयम् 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 तन्मे मनः शिवसङ्कल्पमस्तु तन्मे मनः शिवसङ्कल्पमस्तु सूक्ष्मात् सूक्ष्मतरं ज्ञेयम् तन्मे मनः शिवसङ्कल्पमस्तु सूक्ष्मात् सूक्ष्मतरं ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु सूक्ष्मात् सूक्ष्मतरं ज्ञेयम् तन्मे मनः शिवसङ्कल्पमस्तु सूक्ष्मात् सूक्ष्मतरं ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु सूक्ष्मात् सूक्ष्मतरं ज्ञेयम् तन्मे मनः शिवसङ्कल्पमस्तु सूक्ष्मात् सूक्ष्मतरं ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु सूक्ष्मात् सूक्ष्मतरं ज्ञेयम् तन्मे मनः शिवसङ्कल्पमस्तु सूक्ष्मात् सूक्ष्मतरं ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु सूक्ष्मात् सूक्ष्मतरं ज्ञेयम् तन्मे मनः शिवसङ्कल्पमस्तु सूक्ष्मात् सूक्ष्मतरं ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु सूक्ष्मात् सूक्ष्मतरं ज्ञेयम् तन्मे मनः शिवसङ्कल्पमस्तु सूक्ष्मात् सूक्ष्मतरं ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु सूक्ष्मात् सूक्ष्मतरं ज्ञेयम् तन्मे मनः शिवसङ्कल्पमस्तु सूक्ष्मात् सूक्ष्मतरं ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु सूक्ष्मात् सूक्ष्मतरं ज्ञेयम् तन्मे मनः शिवसङ्कल्पमस्तु सूक्ष्मात् सूक्ष्मतरं ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु सूक्ष्मात् सूक्ष्मतरं ज्ञेयम् तन्मे मनः शिवसङ्कल्पमस्तु सूक्ष्मात् सूक्ष्मतरं ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु सूक्ष्मात् सूक्ष्मतरं ज्ञेयम् तन्मे मनः शिवसङ्कल्पमस्तु सूक्ष्मात् सूक्ष्मतरं ज्ञेयम् तन्मे मनः शिवसङ्कल्पमस्तु सूक्ष्मात् सूक्ष्मतरं ज्ञेयम् तन्मे मनः शिवसङ्कल्पमस्तु अचिन्त्यं च प्रमेयं च व्यक्ताव्यक्तपरं च यत् सूक्ष्मात् सूक्ष्मतरं ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु अचिन्त्यं च प्रमेयं च व्यक्ताव्यक्तपरं च यत् सूक्ष्मात् सूक्ष्मतरं ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु
अचिन्त्यं च प्रमेयं च व्यक्ताव्यक्तपरं च यत् सूक्ष्मात् सूक्ष्मतरं ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु येन द्यौः पृथिवी चान्तरिक्षं च ये पर्वताः प्रदिशो दिशश्च येनेदं जगद्व्याप्तं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु ये मनो हृदयं ये च देवा ये दिव्या आपो ये सूर्यरश्मिः ते श्रोत्रे चक्षुषी सञ्चरन्तं तन्मे मनः शिवसङ्कल्पमस्तु अचिन्त्यं च प्रमेयं च व्यक्ताव्यक्तपरं च यत् सूक्ष्मात् सूक्ष्मतरं ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु येन द्यौ पृथिवी चान्तरिक्षं च ये पर्वता प्रदिशो दिशश्च येनेदं जगत्व्याप्तं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु ये मनोहृदये ये च देवा ये दिव्या आपो ये सूर्यरश्मिः ते श्रोत्रे चक्षुषे सञ्चरन्तं तन्मे मनः शिवसङ्कल्पमस्तु अचिन्त्यं च प्रमेयं च व्यक्ताव्यक्तपरं च यत् सूक्ष्मात् सूक्ष्मतरं ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु ये नद्यौ पृथिवी चान्तरिक्षं च ये पर्वताः प्रदिशो दिशश्च येनेदं जगत्व्याप्तं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु ये मनो हृदये ये च देवा ये दिव्या आपो ये सूर्यरश्मिः ते श्रोत्रे चक्षुषे सञ्चरन्तं तन्मे मनः शिवसङ्कल्पमस्तु अचिन्त्यं च प्रमेयं च व्यक्ताव्यक्तपरं च यत् सूक्ष्मात् सूक्ष्मतरं ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत् परिगृहीतममृतेन सर्वम् येन यज्ञस्त्रायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माणि प्रचरन्ति धीरा यतो वाचा मनसा चारुयन्ति यत् सम्मितं मनः सञ्चरन्ति तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीषिणो यज्ञे कृण्वन्ति विदथेषु धीराः यदपूर्वं यक्षमन्तं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुदचेतो धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासु यस्मान्न ऋते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु शुशारविरष्टानि वयं मनुष्यान्मे नियुते पशुभिर्वाजिनीवान् प्रविष्टे यदचरय्यविष्टं तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचस्तामययोगुंसि यस्मिन् प्रतिष्ठा रशनाभाविभारा आह यस्मिद्गश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यदत्र षष्ठं दृशतगुं सुवेयै यज्ञस्य गुह्यन्नवनावमाय्यम् दश पञ्च त्रिगुंशते यत्परं तन्मे मनः शिवसङ्कल्पमस्तु यज्जाग्रतो दूरमुदयितु सर्वं तत्सुप्तश्च तथैवेति दूरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येनेनो विश्वं जगतो बभूव ये देवापि महतो जातवेदाः तदेवाग्निस्तद्वायुस्तत्सूर्यस्तदु चन्द्रमास्तन्मे मनः शिवसङ्कल्पमस्तु ये नद्यौः पृथिवी चान्तरिक्षं च ये पर्वताः प्रदिशो दिशश्च येनेदं
जगद्व्याप्तं प्रजानां तन्मे मनः शिव सङ्कल्पमस्तु ये मनोहृदये ये च देवा ये दिव्या आपो ये सूर्यरश्मिः ये श्रोत्रे चक्षुषी सञ्चरन्तं तन्मे मनः शिव सङ्कल्पमस्तु अचिन्त्यं च प्रमेयं च व्यक्ताव्यक्तपरं च यत् सूक्ष्मात् सूक्ष्मतरं ज्ञेयं तन्मे मनः शिव सङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत् परिगृहीतममृतेन सर्वम् येन यज्ञस्त्रायते सप्तहोता तन्मे मनः शिव सङ्कल्पमस्तु येन कर्माणि प्रचरन्ति धीरा यतो वाचा मनसा चारुयन्ति यत्संवितं मनः सञ्चरन्ति तन्मे मनः शिव सङ्कल्पमस्तु येन कर्माण्यपसो मनीषिणो यज्ञे कृण्वन्ति विततेषु धीराः यदपूर्वं यक्षमन्तं प्रजानां तन्मे मनः शिव सङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिव सङ्कल्पमस्तु तुषारतिरश्वानि वयं मनुष्यान् मे नियुते पशुभिर्वाजिनीवान् हृत्प्रविष्टं यदचरं यविष्ठं तन्मे मनः शिव सङ्कल्पमस्तु यस्मिन् ऋचः सामयजोगुंषि यस्मिन् प्रतिष्ठा रशनाभाविभारा यस्मिज्ञश्चित्तगं सर्वमोतं प्रजानां तन्मे मनः शिव सङ्कल्पमस्तु यदत्र षष्ठं त्रिशतगुं सुवीर्यै यज्ञस्य गुह्यन्नवनावमाय्यम् दश पञ्च त्रिगुंशतं यत्परं तन्मे मनः शिव सङ्कल्पमस्तु यज्जाग्रतो दूरमुदयितु सर्वं तत्सुप्तस्य तथैवेति दूरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिव सङ्कल्पमस्तु येनेदौ विश्वं जगतो बभूव ये देवापि महतो जातवेदाः तदेवाग्निस्तद्वायुस्तत्सूर्यस्तदु चन्द्रमाः तन्मे मनः शिव सङ्कल्पमस्तु ये नद्यौ पृथिवी चान्तरिक्षं च ये पर्वता प्रदिशो दिशश्च येनेदं जगत्व्याप्तं प्रजानां तन्मे मनः शिव सङ्कल्पमस्तु ये मनोहृदये ये च देवा ये दिव्या आपो ये सूर्यरश्मिः ते श्रोत्रे चक्षुषे सञ्चरन्तं तन्मे मनः शिव सङ्कल्पमस्तु अचिन्त्यं च प्रमेयं च व्यक्ताव्यक्तपरं च यत् सूक्ष्मात् सूक्ष्मतरं ज्ञेयं तन्मे मनः शिव सङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत् परिगृहीतममृतेन सर्वम् येन यज्ञस्त्रायते सप्तहोता तन्मे मनः शिव सङ्कल्पमस्तु येन कर्माणि प्रचरन्ति धीरा यतो वाचा मनसा चारुयन्ति यत्संवितं मनः सञ्चरन्ति तन्मे मनः शिव सङ्कल्पमस्तु येन कर्माण्यपसो मनीषिणो यज्ञे कृण्वन्ति विदतेषु धीराः यदपूर्वं यक्षमन्तं प्रजानां तन्मे मनः शिव सङ्कल्पमस्तु यत्प्रज्ञानमुद चेतो धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिव सङ्कल्पमस्तु तुषारधिरश्वानि वयं मनुष्यान् मे नियुते पशुभिर्वाजिनीवान् प्रविष्टं यदचरं यविष्ठं तन्मे मनः शिव सङ्कल्पमस्तु
यस्मिन् ऋचः सामयजो पुंसि यस्मिन् प्रतिष्ठा रशनाभाविभाराः यस्मिज्ञश्चित्तकं सर्वमोतं प्रजानान् तन्मे मनः शिवसङ्कल्पमस्तु यदत्र षष्ठं त्रिशतकं सुवीर्यै यज्ञस्य गुह्यन्नवनावमायेयम् दश पञ्चत्रिपुंशतं यत्पदं तन्मे मनः शिवसङ्कल्पमस्तु यज्जाग्रतो दूरमुदयितु सर्वं तत्सुप्तस्य तथैवेति दूरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येनेनो विश्वं जगतो बभूव ये देवापि महतो जातवेदाः तदेवाग्निस्तद्वायुस्तत्सूर्यस्तदु चन्द्रमास्तन्मे मनः शिवसङ्कल्पमस्तु ये नद्यो पृथिवी चान्तरिक्षं च ये पर्वताः प्रदिशो दिशश्च येनेदं जगत्व्याप्तं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु ये मनोहृदये ये च देवा ये दिव्या आपो ये सूर्यरश्मिः ते श्रोत्रे चक्षुषे सञ्चरन्तं तन्मे मनः शिवसङ्कल्पमस्तु अचिन्त्यं च प्रमेयं च व्यक्ताव्यक्तपरं च यत् सूक्ष्मात् सूक्ष्मतरं ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु